ॐ नमो भगवते वासुदेवाय। अष्टमस्कन्धः अथैकविंशोऽध्यायः। श्रीशुक उवाच सत्यं समीक्ष्याब्जभवो नखेन्दुभिर्हता स्वधामा द्युतिरावृतोऽभ्यगात् मरीचिमिश्रा ऋषयो बृहद्व्रताः सनन्दनाद्या नरदेवयोगिनः वेदोपवेदा तर्केतिहासाङ्गपुराणसंहिताः ये चापरे योगसमीरदीपिता ज्ञानाग्निनारन्धितकर्मकल्मषाः ववन्दिरे यत्स्मरणानुभावतः स्वायम्भुवं धाम गता अकर्मकम् अथाङ्घ्रये प्रोन्नमिताय विष्णु रूपाहरत्पद्मभवोर्हणोदकम् समार्ज्य भक्त्याभ्यगृणाच्छुचिस्रवा यन्नाभिपङ्केरुहसम्भवः स्वयं धातुः कमण्डलुजलं तदुरुक्रमस्य पादावने जनपवित्रतया नरेन्द्र स्वर्धुन्यभून्नभसि सा पतति निमार्ष्टि लोकात्रयं भगवतो विशदेव कीर्तिः ब्रह्मादयो लोकनाथाः स्वनाथाय समादृताः सानुगा बलिमा जहरुः संक्षिप्तात्मविभूतये तोयैः समर्हणैः स्रग्भिर्दिव्यगन्धानुलेपनैः धूपैर्दीपैः सुरभिभिर्लाजाक्षतफलाङ्कुरैः स्तवनैर्जयशब्दैश्च तद्वीर्यमहिमाङ्कितैः नृत्यवादित्रगीतैश्च शङ्खदुन्दुभिनिःस्वनैः जाम्बवानृक्षराजस्तु भेरीशब्दैर्मनोजवः विजयं दिक्षु सर्वासु महोत्सवमघोषयत् महीं सर्वां हृतां दृष्ट्वा त्रिपदव्याजयाज्ञया ऊचुः स्वभर्तुरसुरा दीक्षितस्यात्ममर्षिताः न वा अयं ब्रह्मबन्धुर्विष्णुर्मायाविनां वरः द्विजरूपप्रतिच्छन्नो देवकार्यं चिकीर्षति अनेन याचमानेन शत्रुणा वटुरूपिणा सर्वस्वं नो हृतं भर्तुर्न्यस्तदण्डस्य बर्हिषि सत्यव्रतस्य सततं दीक्षितस्य विशेषतः नानृतं भासितुं शक्यं ब्रह्मण्यस्य दयावतः तस्मादस्य वधो धर्मो भर्तुः शुश्रूषणं च नः इत्यायुधानि जगृहुर्बलेरनुचरासुराः ते सर्वे वामनं हन्तुं शूलपट्टिसपाणयः अनिच्छतो बले राजन् प्राद्रवञ्जातमन्यवः तानभिद्रवतो दृष्ट्वा दितिजानीकपान् नृप
प्रहस्यानुचरा विष्णोः प्रत्यसेधन्नुदायुधाः नन्दः सुनन्दोऽथ जयो विजयः प्रबलो बलः कुमुदः कुमुदाक्षश्च विश्वक्सेनः पतत्रिराट् जयन्तः श्रुतदेवश्च पुष्पदन्तोऽथ सात्वतः सर्वे नागायुतप्राणाश्चमूं ते जघ्नुरासुरीं हन्यमानान् स्वकान् दृष्ट्वा पुरुषानुचरैर्बलिः वारयामास संरब्धान् काव्यशापमनुस्मरान् हे विप्रचित्ते हे राहो हे नेमे श्रूयतां वचः मा युध्यत निवर्तध्वं ननः कालोऽयमर्थकृत् यः प्रभुः सर्वभूतानां सुखदुःखोपपत्तये तं नातिवर्तितुं दैत्याः पौरुषैरीश्वरः पुमान् यो नो भवाय प्रागासि दभवाय दिवौकसां स एव भगवानद्य वर्तते तद्विपर्ययम् बलेन सचिवैर्बुद्ध्या दुर्गैर्मन्त्रौषधादिभिः सामादिभिरुपायैश्च कालं नात्येति वै जनः भवद्भिर्निर्जिता हेते बहुशोऽनुचरा हरेः दैवेनर्धैस्त एवाद्य युधि जित्वा नदन्ति नः एतान् वयं विजेष्यामो यदि दैवं प्रसीदति तस्मात् कालं प्रतीक्षध्वं यो नोऽर्थत्वाय कल्पते। श्रीशुक उवाच पत्युर्निगदितं श्रुत्वा दैत्यदानवयूथपाः रसां निविविशुराजन् विष्णुपार्षदताडिताः अथ तार्क्ष्यसुतो ज्ञात्वा विराट् प्रभुचिकीर्षितं बबन्धवारुणैः पाशैर्बलिं सौत्येह निक्रतौ हाहाकारो महानासीत् रोदस्योः सर्वतो दिशां गृह्यमाणे सुरपतौ विष्णुना प्रभविष्णुना तं बद्धं वारुणैः पाशैर्भगवानाह वामनः नष्टश्रियं स्थिरप्रज्ञ मुदारयशसं नृप पदानि त्रीणि दत्तानि भूमेर्मह्यं त्वया सुर द्वाभ्यां क्रान्ता मही सर्वा तृतीयमुपकल्पय यावत्तपत्यसौ गोभिर्यावदिन्दुः सहोडुभिः यावद्वर्षति पर्जन्यस्तावती भूरियं तव पदैकेन मया क्रान्तो भूर्लोकः खं दिशस्तनोः स्वर्लोकस्तु द्वितीयेन पश्यतस्ते स्वमात्मना प्रतिश्रुतमदातुस्ते निरये वासयिष्यते विषत्वं निरयं तस्मात् गुरुणा चानुमोदितः वृथा मनोरथस्तस्य दूरे स्वर्गः पतत्यधः प्रतिश्रुतस्यादानेन योऽर्थिनं विप्रलम्भते विप्रलब्धो ददामीति त्वयाहं चाढ्यमानिना तद्व्यलीकफलं भुङ्क्ष्व निरयं कतिचित् समाः। ओम जय जय श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायामष्टमस्कन्धे वामनप्रादुर्भावे बलिनिग्रहो नामैकविंशोऽध्यायः। श्रीकृष्णार्पणमस्तु।